सुश्रुतसंहिता शारीरस्थानं प्रथमोऽध्यायः। अथात सर्वभूतचिन्ताशारीरं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिः सर्वभूतानां कारणम् अकारणं सत्त्वरजस्तमो लक्षणम् अष्टरूपम् अखिलस्य जगतः सम्भवहेतुः अव्यक्तं नाम तदेकं बहूनां क्षेत्रज्ञानाम् अधिष्ठानं समुद्र इव औदकानां भावानां। तस्मात् अव्यक्तान् महानुत्पद्यते तल्लिंग एव। तल्लिंगाच्च महतः तल्लक्षण एव अहंकार उत्पद्यते। सत्रिविधो वैकारिकस्तैजसो भूतादिः इति। तत्र वैकारिकादहंकारात् तैजससहाय्यात् तल्लक्षणान्येव एकादश इन्द्रियाणि उत्पद्यन्ते। तद्यथा श्रोत्रत्वक् चक्षुर्जिह्वा घ्राण वाग् हस्त उपस्थ पायुपाद मनांसि इति। तत्र पूर्वाणि पञ्च बुद्धीन्द्रियाणि इतराणि पञ्च कर्मेन्द्रियाणि उभयात्मकं मनः। भूतादेरपि तैजससहाय्यात् तल्लक्षणान्येव पञ्चतन्मात्राण्युत्पद्यन्ते। शब्दतन्मात्रं स्पर्शतन्मात्रं रूपतन्मात्रं रसतन्मात्रं गन्धतन्मात्रम् इति। तेषां विशेषाः शब्दस्पर्शरूपरसगन्धाः। तेभ्यो भूतानि व्योम अनिल अनल जल उर्व्यः। एवम् एषा तत्त्वचतुर्विंशतिर्व्याख्याता। तत्र बुद्धीन्द्रियाणां शब्दादयो विषयाः। कर्मेन्द्रियाणां यथासंख्यं वचन आदान आनंद विसर्ग विहरणानि। अव्यक्तं महान् अहंकार पञ्चतन्मात्राणि चेत्यष्टो प्रकृतयः। शेषाः षोडश विकाराः। स्वस्वश्चैषां विषयोऽधिभूतं स्वयम् अध्यात्मम् अधिदैवतम् अथ बुद्धेर्ब्रह्मा अहंकारस्य ईश्वरः मनसश्चन्द्रमाः दिशश्रोत्रस्य त्वचो वायुः सूर्यश्चक्षुषः रसनस्यापः पृथिवीघ्राणस्य वाचोऽग्निः हस्तयोरिन्द्रः पादयोर्विष्णुः पायोर्मित्रः प्रजापतिरुपस्थस्य इति। तत्र सर्व एव अचेतन एष वर्गः पुरुष पञ्चविंशतितमः कार्यकारणसंयुक्तश्चेतयिता भवति। सति अपि अचैतन्ये प्रधानस्य पुरुषकैवल्यार्थं प्रवृत्तिम् उपदिशन्ति। क्षीरादींश्चात्र हेतून् उदाहरन्ति। अत ऊर्ध्वं प्रकृतिपुरुषयोः साधर्म्यवैधर्म्ये व्याख्यास्यामः। तद्यथा उभौ अपि अनादि उभौ अपि अनन्तौ उभौ अपि अलिङ्गौ उभौ अपि नित्यौ उभौ अपि अनपरौ उभौ च सर्वगतौ इति। एका तु प्रकृतिः अचेतना त्रिगुणा बीजधर्मिणी प्रसवधर्मिणी अमध्यस्थधर्मिणी चेति। बहवस्तु पुरुषाश्चेतनावन्तो अगुणा अबीजधर्माणो अप्रसवधर्माणो मध्यस्थधर्माणश्चेति। तत्र कारणानुरूपं कार्यम् इति कृत्वा सर्व एव एते विशेषाः सत्त्वरजस्तमोमया भवन्ति। तदाञ्जनत्वात् तन्मयत्वाच्च तद्गुणा एव पुरुषा भवन्ति इति एके भाषन्ते। वैद्यके तु स्वभावमीश्वरं कालं यदृच्छान्यतिं तथा परिणामं च मन्यन्ते प्रकृतिं पृथुदर्शिनः। तन्मयान्येव भूतानि तद्गुणान्येव चादिशेत्। तैश्च तल्लक्षणकृत्स्नो भूतग्रामो व्यजन्यत। तस्योपयोगो विहितश्चिकित्सां प्रति सर्वदा भूतेभ्यो हि परं यस्मान्नास्ति चिन्ता चिकित्सिते। यतो अभिहितं तत्सम्भवद्रव्यसमूहो भूतादिरुक्तः। भौतिकानि चेन्द्रियाणि आयुर्वेदे वर्ण्यन्ते तथेन्द्रियार्थाः। भवति चात्र इन्द्रियेणेन्द्रियार्थं तु स्वं संगृह्णाति मानवः। नियतं तुल्ययोनित्वा नान्ये नान्यम् इति स्थितिः। न च आयुर्वेदशास्त्रेषु उपदिश्यन्ते सर्वगता क्षेत्रज्ञा नित्याश्च। असर्वगतेषु च क्षेत्रज्ञेषु नित्यपुरुषख्यापकान् हेतून् उदाहरन्ति। आयुर्वेदशास्त्रेषु असर्वगता क्षेत्रज्ञा नित्याश्च।
तिर्यग्योनि मानुषदेवेषु संचरन्ति धर्माधर्मनिमित्तं त एते अनुमानग्राह्या परमसूक्ष्माश्चेतनावन्तः शाश्वता लोहितरेतसोस्तन्निपातेषु अभिव्यज्यन्ते यतोऽभिहितं पञ्चमहाभूतशरीरी समवायपुरुषः इति स एष कर्मपुरुषश्चिकित्सादिकृतः तस्य सुखदुःखे इच्छाद्वेषौ प्रयत्नप्राणापानौ उन्मेषनिमेषौ बुद्धिर्मनःसङ्कल्पो विचारणा स्मृतिर्ज्ञानम् अध्यवसायो विषयोपलब्धिश्च गुणाः सात्विकास्तु आनृशंस्यं संविभागरुचिता तितिक्षा सत्यं धर्म आस्तिक्यं ज्ञानं बुद्धिर्मेधा स्मृतिर्धृतिर् अनभिषङ्गश्च राजसास्तु दुःखबहुलता अटनशीलता अधृतिः अहङ्कार आनृतिकत्वम् अकारुण्यं दम्भो मानो हर्षकामक्रोधश्च तामसास्तु विषादित्वं नास्तिक्यम् अधर्मशीलता बुद्धेर्निरोधो ज्ञानं दुर्मेधस्त्वम् अकर्मशीलता निद्रालुत्वञ्चेति आन्तरिक्षाः शब्दशब्देन्द्रियं सर्वच्छिद्रसमूहो विविक्तता च वायव्यास्तु स्पर्शस्पर्शेन्द्रियं सर्वचेष्टासमूहः सर्वशरीरस्पन्दनं लघुता च तैजसास्तु रूपं रूपेन्द्रियं वर्णस्सन्तापो भ्राजिष्णुता पक्तिरमर्षस्तैक्ष्ण्यं शौर्यं च आप्यास्तु रसो रसनेन्द्रियं सर्वद्रवसमूहो गुरुता शैत्यं स्नेहो रेतश्च पार्थिवास्तु गन्धो गन्धेन्द्रियं सर्वमूर्तसमूहो गुरुता चेति तत्र सत्त्वबहुलम् आकाशं रजोबहुलो वायुः सत्त्वरजोबहुलोऽग्निः सत्त्वतमो बहुला आपः तमोबहुला पृथिवी इति श्लोकौ चात्र भवतः अन्योन्यानुप्रविष्टानि सर्वाण्येतानि निर्दिशेत् स्वे स्वे द्रव्ये तु सर्वेषां व्यक्तं लक्षणमीष्यते अष्टौ प्रकृतयः प्रोक्ता विकाराः षोडशैव तु क्षेत्रज्ञश्च समासेन स्वतन्त्रपरतन्त्रयोः इति सुश्रुतसंहितायां शारीरस्थाने सर्वभूतचिंता शारीरं नाम प्रथमोऽध्यायः। नमस्कार। प्रस्तुतकर्ता वैद्य ऋषिकेश बाळकृष्ण मेत्रे। मोबाईल नंबर 9422016871। आमची वेबसाईट www.metre